श्री पतंजलींनी लिहिलेल्या योगसूत्रामधील भाग 2 साधनपादमधील सर्व सूत्रे. तपस्वाध्यायेश्वर प्राणिधानानि क्रियायोगः समाधि भावनार्थ क्लेशतनुकरणार्थश्च अविद्या अस्मिता रागद्वेषा अभिनिवेशा क्लेशः अविद्या क्षेत्रमुतरेषा प्रसुप्ततनुविच्छिन्नोदाराणाम् अनित्या शुचि दुःखात्मसु नित्यशुचि सुखात्मख्यातिरविद्यः दुर्गदर्शनशक्तोरेकात्मत्वेत्वास्मितः सुखानुशयी रागः दुःखानुशयी द्वेषः स्वरसवाही विदुषोऽपि तदारूढो अभिनिवेशः ते प्रति प्रसवहेया सूक्ष्मः ध्यानहेया सद्वृत्तयः क्लेशमूलः कर्माशयो दृष्टादृष्टजन्मवेदनीयः सति मूले तद्विपाको जातार्युभोर्गः ते हराद परितापफलः पुण्यापुण्यहेतुत्वात् परिणामतापसंस्कार दुःखदोर्गूर्न वृत्तिविरोधश्च दुःखमेवं सर्वविवेकिनः हेयं दुःखमनागतम् दृष्टदृश्ययो संयोगो हेयहेतुः प्रकाशक्रियास्थितिशीलं बुद्धीन्द्रियात्मकः भोगापवर्तार्च दृश्यम् विशेषविशेषलिङ्गमात्रलिङ्गानि गुणपर्वाणि दृष्टादृश्यमात्रः शुद्धोऽपि प्रत्ययानोपश्यः तदर्थ एवं दृश्यत्सात्मः कृतार्थप्रति नष्टं तदन्यसाधारणत्वात् स्वस्वामिशक्तो स्वरूपोपलब्धिहेतुः संयोगः तस्य हेतुरविद्यः तद्भावा संयोगभावो हानं तदृशो कैवल्यम् विवेकख्यातिर्विप्लवाहानोपायः तस्य पस्तब्धा प्राणभूमो प्रज्ञः योगानुष्ठानादशुद्धिक्षये ज्ञानदीप्तिराविवेकख्यातिः यमनियमासनप्राणायाम प्रत्याहार धारणा ध्यान समाधो अष्टांगानि अहिंसा सत्यास्तेय ब्रह्मचर्या अपरिग्रह यमः जातिदेशकालसमयान्वच्छिन्ना सार्वभौमो महाव्रतम् शौच सन्तोष तपसाध्यायेश्वर प्राणिधानानि नियमः वितर्कबाधेन प्रतिपक्षभावम् वितर्काहिंसा दया कृतकारिता नमोदिता लोभक्रोधमोहपूर्वका मृदुमध्यादिमात्रा दुःखज्ञानान्तफला इति प्रतिपक्षभावनम् अहिंसा प्रतिष्ठाया तस्मिन्नेन्धो वैरत्यागः सत्यप्रतिष्ठाया क्रियाफलश्रेयत्वम् अस्तेयप्रतिष्ठाया सर्वरत्नोपस्थानम् ब्रह्मचर्यप्रतिष्ठाया वीर्यलाभः अपरिग्रहस्थैर्ये जन्मकथन्ता सम्बोधः शौचसाङ्गजुगुप्सापरेरसंसर्गः सत्त्वशुद्धि सौमन्यस्यैकाग्रेन्द्रिय जयात्मदर्शनयोगत्वानि च सन्तोषानुदुत्तमसुखलाभः कायेन्द्रियसिद्धिरशुद्धिक्षयापयसः स्वाध्यायेदिष्टदेवता सप्रयोगः समाधिसिद्धिरीश्वरप्राणिधानात् स्थिरसुखमासनम् प्रयत्नशैथिल्यानन्तसमापत्तिभ्याम् ततो द्वन्द्वानुभिघातः
तस्मिन्मति श्वासप्रश्वासयोर्गति विच्छेदः प्राणायामः। स तु बाह्याभ्यन्तरस्तम्भवृत्तिरदेशकालसङ्ख्याभिः दीर्घसूक्ष्मः। बाह्याभ्यन्तरविषयाक्षेपी चतुर्थः। ततः क्षीयते प्रकाशावरणम्। धारणासु च योग्यतः मनसः स्वविषया सप्रयोगा चित्तस्वरूपानुकार इवेन्द्रियाणां प्रत्याहारः। ततः परमावश्येन्द्रियाणाम् इति साधनपादः।